ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। त्रयोदश श्लोकतः आरभ्य एकवारम् उच्चारणं कुर्मः। शक्तिद्वयं हि मायाया शक्तिद्वयं हि मायया विक्षेपावृतिरूपकम् विक्षेपावृतिरूपकम् विक्षेपशक्तिर्लिङ्गादि विक्षेपशक्तिर्लिङ्गादि ब्रह्माण्डान्तं जगत्सृजेत् ब्रह्माण्डान्तं जगत्सृजेत् सृष्टिर्नाम ब्रह्मरूपे सृष्टिर्नाम ब्रह्मरूपे सच्चिदानन्दवस्तुनि सच्चिदानन्दवस्तुनि अब्धौ फेनादिवत् सर्व अब्धौ वेदादिवत्सर्वः नामरूपप्रसारणा नामरूपधारणा सृष्टिः नाम सृष्टिः नाम अर्थात सृष्टिः इत्युक्ते सृष्टिः इत्युक्ते किम् सृष्टिः कथम् इति वक्तुं तात्पर्यमस्ति। सृष्टिः इत्युक्ते किम् इति बोधयति। सृष्टिः इत्युक्ते सच्चिदानन्दवस्तुनि ब्रह्मरूपे सर्वनामरूपप्रसारणा इति सृष्टिः। कथमिति यथा अब्धौ सागरे फेनादिः इति फेनादिवत् सच्चिदानंद वस्तु सच्चित आनंद वस्तु परमात्मनः स्वरूप निर्धारणे सच्चित आनंद स्वरूपम ब्रह्म इति उच्यते।
सच्चित् आनंद स्वरूपः परमात्मा इति उच्यते। सत्स्वरूपः, चित्स्वरूपः, आनंद स्वरूपः इति सच्चिदानंद स्वरूपः। सत् अर्थात सदा सर्वदा वर्तते, चित् अर्थात बोधरूपः, आनंद इत्युक्ते आनंद स्वरूपः, सुख स्वरूपः इति ब्रह्मणः स्वरूपम्। तद्यत् ब्रह्मणः स्वरूपमस्ति तस्मिन् एव ब्रह्मरूपे एषा सृष्टिः वर्तते। तस्मिन् एव ब्रह्मरूपे एषा सृष्टिः वर्तते इत्युक्ते ब्रह्म एव अस्ति, परन्तु किंचित् पृथक् रूपेण यत् प्रतीयते। यतो हि सृष्टिः यत् प्रतीयते एषा सृष्टिः उत्पद्यते, वर्तते, लीयते च, लयं प्राप्नोति, उत्पन्ना भवति, उत्पद्यते। अस्माकं पुरतः विद्यमाना अस्ति सृष्टिः, अतः स्थितापि अस्ति। परन्तु एतद् यत् किमपि स्थितं वर्तते तत् पश्यामः चेत् एकैकं पृथक् पृथक् किमपि नाम अस्ति, आकारः अस्ति, रूपमस्ति। आकारः रूपम् इति आकारः अपि रूपमिति उच्यते, वर्णः अपि रूपमिति उच्यते। यथा मुखम् इति उच्यते तदा केवलं कृष्णवर्णः गौरवर्णः इति मात्रं न स्वीक्रियते, तस्य आकारं स्वीकृत्य मुखमिति वदामः। यथा पुष्पम् इति पुष्पं स्वीकुर्मः तर्हि पुष्पस्य वर्णमात्रमेव तस्य रूपं न भवति, तस्य आकारः अपि तत्र स्वीक्रियते। एवं रूपं यदा वदामः तदा रूपे आकृतिरपि भवति, वर्णः अपि भवति। इति रूपं सृष्टौ एकैकमपि पदार्थं पश्यामः, सर्वोऽपि पदार्थः तस्य कस्यचित् किंचित् वा कमचित् वा कथंचित् वा कश्चित् वा आकारः वर्तते, आकार प्रकारः अस्ति, तथैव वर्णः अपि अस्ति। एवं पुरतः विद्यमानं जगत् सृष्टिः सम्पूर्णम् एतस्य रूपम् आकारः परिवर्त्यते। एतत् विद्यमानं रूपम् आकारः यतो हि पृथक् पृथक् अस्ति, अतः परिचयार्थं पृथक् पृथक् तस्य नामानि दत्तानि सन्ति। उदाहरणं यथा पर्वतेषु बहवः पर्वताः सन्ति, अतः हिमालयः इति पर्वतः, मलयाचलम् इति पर्वतः, सह्याद्रि इति पर्वतः, रैवतक इति पर्वतः। एवं भिन्न भिन्न पर्वतानां नामानि सन्ति, पर्वतमालाः इति उच्यन्ते। एकस्मिन् पर्वते अपि पृथक् पृथक् शिखरम् अधिकृत्य पृथक् पृथक् नामानि सन्ति। त्रिकूटपर्वतः अथवा शेषपर्वतः उत भिन्न भिन्न पर्वतानां नामानि सन्ति। एवं पर्वतानां यथा नामानि तथा एकस्मिन् पर्वते भिन्न भिन्न शिखराणामपि नामानि, तेषां स्थानानामपि नामानि। एवं नाम रूप इत्येव सम्पूर्णे ब्रह्मांडे अस्माभिः दृश्यते। भूमिः अस्ति, पृथ्वी अस्ति, पृथिव्यां भिन्न भिन्न भागमधिकृत्य तस्य पुनः पृथक् पृथक् देशरूपेण नामानि सन्ति।
एकः देशः इति उच्यते चेत् तस्मिन् पृथक् पृथक् राज्यानि सन्ति। एकं राज्यम् इति उच्यते चेत् पृथक् पृथक् जनपदानि सन्ति। एकं जनपदम् इति उच्यते चेत् पृथक् पृथक् नगराणि सन्ति, ग्रामाः सन्ति। ग्रामेषु गृहाणि सन्ति, नगरेषु अपि आवासाः सन्ति। अतः एकस्य एव ब्रह्मणः यथा एकस्याः एव पृथिव्याः भारतम्, अमेरिका इत्यादि भिन्न भिन्न नामानि सन्ति, यथा एकस्येव देशस्य राज्यम् अधिकृत्य भिन्न भिन्न नामानि सन्ति, एकस्येव राज्यस्य लघुक्षेत्रम् अधिकृत्य भिन्न भिन्न जनपद नामानि सन्ति, ग्राम पर्यन्तं चिन्तयामश्चेत् एवमेव एकमेव अद्वितीयं ब्रह्म, तस्मिन् अद्वितीये ब्रह्मणि एतत् सम्पूर्णं यत् प्रतीयते तस्य पृथक् पृथक् नामानि कल्पितानि सन्ति। नाम सर्वमपि व्यवहारार्थमस्ति। एतस्याम् एव सृष्ट्याम् उत्पन्नाः ये देहाः सन्ति, देहेषु चलदेहाः, अचलदेहाः, अचलदेहाः पर्वतादयः, चलदेहाः अस्मदादीनां ये जीवाः इति उच्यन्ते। एवम् एकैकं देहमधिकृत्य पृथक् पृथक् नामानि प्राप्तानि सन्ति। तेषां पृथक् पृथक् रूप आकारम् अधिकृत्य रूपमित्यपि उच्यते, अर्थात वर्णं च आकारं च अधिकृत्य रूपमिति उच्यते। एवं सृष्ट्याम् एतत् सर्वं नाम रूप प्रसारण एव अस्ति, अर्थात नाम रूपाणामेव प्रसारणम् अस्ति। कीदृशमस्ति एतद्? यथा अब्धिः, अब्धिः इत्युक्ते समुद्रः, समुद्रः एकः एव अस्ति। एकस्मिन् एव समुद्रे जलमेव अस्ति, जलराशिः, परन्तु जलराशिः तरंगरूपेण, वीचिरूपेण, तदेव जलम बुदबुदरूपेण, तदेव जलम फेनरूपेण। अतः यथा फेनः, बुदबुदः, वीचिः, तरंगः इत्यादिकं वर्तते, एकस्यैव जलस्य पृथक् पृथक् नाम दत्तं, तथैव तावदेव न, एकस्मिन्नेव सागरे सागरस्य एकः भागः भारतदेशं स्पृशति चेत् पुनः भारत अरब, यथा अरब समुद्रः इति उच्यते, तथैव भारतदेशे अस्ति चेत् प्रशांत महासागरम् इत्यादि नाम्ना, हिंद महासागरम् इत्यादि नाम्ना उच्यते। एवं एकस्य एव परमात्मनः यथा एकस्यैव सागरस्य तरंगादि रूपेण भिन्न भिन्न पृथक् पृथक् नामानि सन्ति, तदेव एकस्यैव परमात्मनः पृथक् पृथक् सर्वं नाम रूप इत्यादिकम् उच्यते। इत्युक्ते वास्तविकतया पश्यामः चेत् सृष्टिः ब्रह्माण्डं यत्किमपि अस्माकं पुरतः विद्यते तत् ब्रह्म विहाय अन्यत् किमपि नास्ति। परन्तु स्वरूपे चिन्तयामश्चेत् भेदः दृश्यते। पर्वताः इदानीं सन्ति, सृष्टेः लयः भविष्यति तदा पर्वताः न भविष्यन्ति, नद्यः न भविष्यन्ति, सागराः न भविष्यन्ति, भूमिरपि न भविष्यति। अर्थात एतत् उत्पन्नं सर्वम् इदानीं स्थितमस्ति, लयं प्राप्नोति। तर्हि किं यदि सृष्टिः नाम रूप प्रसारणा एषा या सृष्टिः एतदेव ब्रह्म चेत् ब्रह्म अपि उत्पद्यते। इदानीं ब्रह्म एतद् रूपेण दृश्यते,
यथा एषा सृष्टिः उत्पद्यते तथा ब्रह्म उत्पद्यते इत्यर्थः, तथा ब्रह्म लीयते इत्यर्थः न तथा। एषा स्थितिः कथं जाता अस्ति, केन प्रकारेण, केन माध्यमेन, किं कारणं, तत् अग्रिम श्लोके निर्दिश्यते। श्लोकं पश्यामः। अन्तर्दृग्दृश्ययोर्भेदम् अन्तर्दृश्ययोर्भेदम् अन्तर्दृश्ययोर्भेदम् बहिश्च ब्रह्म सर्गयोः बहिश्च बहिश्च ब्रह्मसर्गयोः ब्रह्मसर्गयोः आवृणोत्यपरा शक्तिः आवृणोत्यपराशक्तिः आवृणोत्यपराशक्तिः सा संसारस्य कारणम् सा सा संसारस्य संसारस्य कारणम् कारणम् अन्तर्दृश्ययोर्भेदम् अन्तर्दृश्ययोर्भेदम् बहिश्च ब्रह्मसर्गयोः बहिस्तम्भसर्गयोः आवृणोत्यपराशक्तिः आवृणोत्यपराशक्तिः सा संसारस्य संसारस्य कारणम् कारणम् अन्तः दृक् दृश्ययोः भेदम् बहिश्च, बहिः च ब्रह्मसर्गयोः, ब्रह्मसर्गयोः भेदम् इत्यर्थः। आवृणोति अपरा शक्तिः सा संसारस्य कारणम्। अन्तः दृग्दृश्ययोः बहिश्च ब्रह्मसर्गयोः भेदम् आवृणोति सा अपरा शक्तिः सा एव संसारस्य कारणम् इत्यन्वयः। पूर्वमस्माभिः त्रयोदशे श्लोके दृष्टमासीत् शक्तिद्वयं हि मायायाः। माया, एतस्याः मायायाः शक्तिद्वयम्। एका शक्तिः विक्षेपारूपा, एका आवृत्ति रूपा अर्थात आवरण रूपा। मायायाः आवरण रूपा शक्तिः, मायायाः विक्षेप रूपा शक्तिः। तत्र विक्षेप रूप शक्ति इत्युक्ते एषा विक्षेप रूप शक्तिः एव ब्रह्मांडान्तं जगत् सृजति, अर्थात समग्र सृष्टेः निर्माणं मायायाः विक्षेप रूपा शक्ति करोति। अर्थात विक्षेप रूप शक्त्या नदी पर्वतादयः सर्वेपि चेतन अचेतनाः जड़ जीवाः अर्थात जड़ाश्च चेतनाश्च इति सर्वेषामपि उपाधिनां निर्माणम् अभवत्। एतद्यद् निर्मितमस्ति तदेव अस्ति विक्षेपः। विक्षेपः इत्युक्ते यथा सागरः शान्ततया तिष्ठति, तस्मिन् सागरे यदा वीचिः अर्थात वीचयः तरंगाः, तरंगानि यदा उत्पद्यन्ते तदा तत्र विक्षोभः इति उच्यते। अर्थात सागरे विक्षोभः इत्युक्ते सागरस्य रूप परिवर्तनम्। तस्मिन् एव यथा तरंगादयः सन्ति, बुद्बुदादयः सन्ति, फेनादयः सन्ति इति भिन्न भिन्न रूपेण विक्षोभः इति। विक्षोभः इत्युक्ते तदेव अस्ति विक्षेपः। अतः विक्षेपः इत्युक्ते शान्तस्वरूपे परमात्मनि भिन्न भिन्न रूपाणां दर्शनम्।
एकम अद्वयम परमात्मा, एकः अद्वयः परमात्मा, एकम अद्वयम ब्रह्म चैतन्यम, तस्मिन् पृथक् पृथक् रूप दर्शनम इत्ते उच्यते विक्षेपः। विक्षेपः इति एषा एका शक्तिः, यया शक्त्या सृष्टिः दृश्यते। मायायाः एव एषा शक्तिः विक्षेप शक्तिः। एषा विक्षेप शक्तिः यदा कार्यं करोति, माया यदा कार्यं करोति, तदा माया सामान्यं कार्यं न करोति। इत्युक्ते संपूर्णं मनः स्थापयित्वा इच्छापूर्वकम् आनंदेन उत्साहेन कार्यं करोति। अतः सामान्यं कार्यं नास्ति। किं किं कृतं, किं किं रचितं, पर्याप्तं करोति, किमपि न त्यजति। अतः सृष्टिं वयं पश्यामः, कीदृशी सृष्टिः इति। एषा माया शक्तिः विक्षेप शक्त्या एतद् यत् करोति, तत् पुनः अत्र किमुक्तं, ब्रह्मरूपे सच्चिदानंद आत्मनि एव सृष्टिः अस्ति। परं ब्रह्मरूप सच्चिदानन्दः तु अस्माभिः न अनुभूयते, न दृश्यते। वयं किं पश्यामः, सृष्टिमेव पश्यामः। न तावदेव, देहः अपि सृष्टिः एव अस्ति। देहम् अधिकृत्य सर्वोपि व्यवहारः अस्ति। अतः देह धर्मान् अधिकृत्य अहं सुखी अहं दुखी इति अनुभवामः खलु। एतत् सर्वमपि यद्यपि परमात्मनि ब्रह्मणि सच्चिदानंद स्वरूपे स्वरूपतया न सन्ति। स्वरूपतया तो सच्चित् आनंद स्वरूपः एव अस्ति परमात्मा। तथापि आनंदः कुत्रापि गतः। ज्ञानस्य का परिभाषा इति, किंचित् जानीमः, अन्यत् किमपि न जानीमः। अद्य अहमस्मि, मरणं भविष्यति, अतः सत्स्वरूपता अपि कुत्र। एवं एषा स्थितिः। इत्युक्ते सृष्टिः इति उत्पद्यते, विलीयते, नश्यते। ब्रह्म न उत्पद्यते, लयस्य प्रश्नः नास्ति, विलयस्य प्रश्नः नास्ति, नाशस्य प्रश्नः नास्ति। इति द्वयोः मध्ये भेदः अस्ति खलु, अन्तरम् अस्ति खलु। द्वयोः अन्तरं किमर्थं न प्रतीयते इत्युक्ते, सृष्टिः सृष्टिरूपेण किमर्थं प्रतीयते, ब्रह्मरूपेण किमर्थं न प्रतीयते। सृष्टिः ब्रह्म द्वयोः भेदः किमर्थं न दृश्यते। भेदः दृश्यते चेत्, यथा अहं भवन्तं पश्यामि अथवा भवतः सर्वान् पश्यामि, तथैव भवन्तः सर्वे मां पश्यन्ति। इति द्वयोः मध्ये भेददृष्टि स्पष्टा अस्ति। तथैव अत्र भेदः किमर्थं न दृश्यते इत्युक्ते, ब्रह्म ब्रह्मरूपेण किमर्थं नानुभूयते इति प्रश्नः अस्ति। तस्य कारणं किमस्ति? तस्य कारणमस्ति ब्रह्मणः एषा या माया शक्तिः अस्ति परमात्मनः, तस्याः माया शक्तेः अपरा शक्तिः आवरण शक्तिः इति। यथा वयं सृष्टौ, तथैव वयं अस्मासु अपि ब्रह्मस्वरूपता नानुभूयते। तदपेक्षया जीवस्वरूपता एव
जीवस्वरूपत्वमेव अनुभूयते, अतः जन्म मरणम् इत्यादि रूपेण भयमस्माकम्। एवम् अत्रापि भेदः इति भेदं दर्शयितुं पुनः अयं भेदः केन प्रकारेण प्राप्तः, किं कारणम् इति निर्दिशति। पश्यतु श्लोकम् एकवारम्। अन्तः दृक्दृश्ययोः भेदं बहिश्च ब्रह्मसर्गयोः भेदं आवृणोति। आवृणोति इत्युक्ते आच्छादयति। अन्तः दृक्दृश्ययोः भेदः, बहिः ब्रह्मसर्गयोः, ब्रह्म च सर्गश्च ब्रह्मसर्गौ, तयोः ब्रह्मसर्गयोः। तो ब्रह्म इति सर्गश्च इति द्वयोः सर्गार्थः सृष्टि, सृष्टि इति द्वयोः भेदः। सृष्टिः ब्रह्म इत्यनयोः भेदः किमर्थं न प्रतीयते इति प्रश्नः अस्ति। तस्य कारणं किमस्ति? यत्र एषा सृष्टिः वर्तते, एषा सृष्टिः कुत्र वर्तते? सच्चिदानंद वस्तुनि परमात्मनि एषा सृष्टिः वर्तते। सच्चिदानंद वस्तुनि परमात्मनि एषा सृष्टिः वर्तते चेत्, उदाहरणं यथा यदि रसम अथवा पेयं किमपि पात्रे, कस्मिंश्चित् पात्रे आनयामः। एकस्मिन् गृहे काष्ठस्य एकं बहु उत्तमं पात्रमासीत्। चषकः, काष्ठस्य चषकः बहु सुन्दरः आसीत्। चषके बहिः भिन्न भिन्न रूपेण आकृतिः अपि आसीत्। सा आकृतिः कस्यचित् वर्णस्य इति न, वर्णद्वारा लेपिता आकृतिः नासीत्, परन्तु तत्र स्वर्णरूपेण, स्वर्णं न स्यात् परन्तु धातुः किमपि तस्यैव पर्णानि पुष्पाणि इति तत्र तस्मिन् काष्ठे स्थापितानि आसन्। काष्ठस्य चषके ततः पेयम् आनीतम्। इदानीं तस्मिन् समये केवलं पेयं पश्यामः अथवा चषकमपि चषकस्य सौन्दर्यं सर्वं पश्यामः? द्वयमपि पश्यामः खलु? एवम् अत्र यदि परमात्मनि एव सृष्टिः अस्ति, सच्चिदानंद वस्तुनि एव सृष्टिः अस्ति, तर्हि केवलं सृष्टिः किमर्थं दृश्यते, चषकः किमर्थं न दृश्यते? यस्मिन् चषके सृष्टिः अस्ति सः चषकः किमर्थं न दृश्यते? तत्पात्रम् इत्युक्ते अधिष्ठानम्। अधिष्ठान ब्रह्म सच्चिदानंद, सच्चिदानंदः एव अधिष्ठानं ब्रह्म अस्ति। तस्मिन् अधिष्ठान ब्रह्मणि एव एषा सृष्टिः चेत् केवलं सृष्टि एव किमर्थं दृश्यते, अधिष्ठानं ब्रह्म किमर्थं नानुभूयते इति प्रश्नः। तस्य पृष्ठतः कारणं किमस्ति? मायायाः आवरण शक्तिः। एषा आवरण शक्तिः किं करोति? अधिष्ठानं ब्रह्म परमात्मानं आच्छादयति। अवगतम्? आवृणोति इत्युक्ते किम् आवृणोति? द्वयोः भेदम् आवृणोति। द्वयोः भेदम् आवृणोति इत्युक्ते अभेदतया दर्शयति। अर्थात चषकं चषक रूपेण न दर्शयति। समग्रं दर्शनं किं भवति? पेयम् आगच्छति इति।
बहुवारं भवति, अस्माकम् अनुभवः अस्ति। वयं यदा चलचित्रं पश्यामः, चलचित्रदर्शनसमये स्क्रीन् भवति खलु। यदा चलचित्रं पश्यामः तदा स्क्रीन् दृश्यते, दृश्यते, परन्तु स्क्रीन् इति दृश्यते, किं दृश्यते? चित्राणि। तत्र चित्राणि गच्छन्ति आगच्छन्ति, गच्छन्ति आगच्छन्ति। चित्राणि इत्युक्ते तस्मिन् स्क्रीन् एतस्य एषा या सीमा अस्ति, सा सीमा अपि न अनुभूयते। किम् अनुभूयते? उदाहरणं यथा यदि फ्लैट् दर्शनं कारयति, विमानं, विमानस्य उड्डयनं भवति चेत् वयं गगनं पश्यामः, गगने फ्लैट् गगनं पश्यामः, परन्तु तत्र स्क्रीन् न दृश्यते। यतोहि गगनं पश्यामः चेत् विशालम् अस्ति, स्क्रीन् तु लघु अस्ति। तत्र वयं गगने एव स्मः, गगने एव विमानं पश्यन्तः स्मः। विमानं यदा अमेरिका देशं प्रति प्राप्नोति, तत्र अवतरणं करोति, अनन्तरम् अमेरिकायाः विशालम् एर्पोर्ट् दृश्यते। कुत्र लघु स्क्रीन्, कुत्र विशालम् एर्पोर्ट्, कुत्र विमानं, विमानस्य सम्पूर्णं दृश्यं, विमाने जनाः। इत्युक्ते तत्र यत् एतत् न दृश्यते, तदस्माकम् अनुभूतिः अस्ति खलु। कारणं किम्? तस्य भेददर्शनं नास्ति, अभेदतया दृश्यते। इत्युक्ते स्क्रीन अर्थात या जवनिका अस्ति, जवनिका स्क्रीन अथवा टीवी स्क्रीन यत्किमपि भवतु, स्क्रीन पुनः तस्मिन् दृश्यमानं चित्रं यद्यपि द्वयमपि पृथक् पृथक् अस्ति, परन्तु तत्र अभेदतया दर्शनं भवति। अभेदतया दर्शनस्य कारणमस्ति तादात्म्यम्, ऐक्यं। तत्र ऐक्यं प्राप्यते। ऐक्यं प्राप्य यदस्ति तद् वस्तुतः वास्तविकं तत् न दृश्यते, अवास्तविकं यत् आवागमनं करोति तत्सर्वं दृश्यते। एषा स्थितिः भवति। एवमेव अत्र सच्चिदानन्दवस्तुनि परमात्मनि एतत् सर्वं मायाशक्त्या रचितमस्ति। मायाशक्त्या रचितं सर्वं दृश्यते, परन्तु यत्र रचितमस्ति तत् न दृश्यते, तस्य भेदः न दृश्यते, तत् पृथक्त्वेन न प्राप्यते इत्यर्थः। इत्युक्ते नास्ति इति नास्ति, अस्ति। अतः अस्ति इति ज्ञातव्यं चेत् तदर्थं विवेकः आवश्यकः भविष्यति। अतः विवेकस्य एषा प्रक्रिया अस्ति। आहत्य उदाहरणं यथा रज्जुसर्पः, रज्जुः सर्पश्च इति द्वयोः पृथक् पृथक् प्रतीतिः अस्ति? नास्ति। सर्पस्य प्रतीतिः अस्ति। सर्पस्य प्रतीतिः अस्ति। यदि रज्जुः न प्रतीयते चेत् सर्पस्य प्रतीतिः अपि न संभवति, परन्तु रज्जुः सर्परूपेण एव प्रतीयते। रज्जुः सर्परूपेण एव प्रतीयते, तस्य कारणं किम्? रज्जुरूप ज्ञानस्य अर्थात रज्जुरूपतायाः उपरि आवरणं, तदेव अस्ति अज्ञानम्। तत् अज्ञानरूप आवरणात् एव रज्जुः रज्जुरूपेण न प्रतीयते, यद्यपि रज्जुः वर्तते तथापि। इति अस्ति मायायाः एषा अज्ञानरूपा शक्तिः। एषा अज्ञानरूपा शक्तिः किं करोति? रज्जुं रज्जुरूपेण न दृश्यते, यतो हि रज्जुं अज्ञानशक्त्या मायाशक्त्या
तदेव अस्ति आवरण शक्तिः। आवरण शक्त्या रज्जुम् आवृणोति। यदा अज्ञानेन अज्ञान शक्त्या रज्जुम् आवृणोति, समस्या तत्र नास्ति। समस्या अनन्तरम् उत्पद्यते। विक्षेप शक्ति द्वारा तस्याः उपरि किं दर्शयति? सर्पं दर्शयति। अतः रज्जुः अस्ति, तत्र सर्पदर्शनम् इति विक्षेपशक्तिः इति विक्षेपशक्त्या तत् इति उच्यते। तद्वत् अधिष्ठान चैतन्यमस्ति। अधिष्ठान चैतन्ये परमात्मनि सच्चिदानंद वस्तुनि एषा सृष्टिः, समग्र सृष्टिः यद् दृश्यते तद् विक्षेपशक्त्या दृश्यते। परन्तु यत् न दृश्यते परमात्मा सच्चिदानंद वस्तु, तस्य कारणं किमस्ति? मायायाः आवरण शक्तिः। अतः आवृणोति अपरा शक्तिः। अपरा एषा या आवृणोति, आवरण शक्ति अस्ति, सा एव मायायाः अपरा शक्तिः इति उच्यते। एषा अपरा शक्तिः यथा बहिः, बहिः इत्युक्ते इदानीं वयं स्वस्वदेहं स्वीकुर्मः। अहम् इति, भवान् इति, भवती इति चिन्तयति। भवान् चिन्तयति, भवती चिन्तयति। सृष्टिं ब्रह्मांडं पश्यति। सृष्टिः ब्रह्मांडं संपूर्णं यत् पश्यति तत् अनन्तरं भवान्। भवान् इदानीं द्रष्टास्ति। ब्रह्मांडं संपूर्णं सृष्टिः जगत् सर्वं दृश्यमस्ति। अतः भवान् द्रष्टा, भवतः पुरतः विद्यमानं दृश्यं यत् दृश्यमस्ति तत् दृश्यं। तस्मिन् एतत् दृश्यं वस्तुतः किमस्ति, कुत्र अस्ति? सच्चिदानंद परमात्मनि अस्ति। परन्तु सच्चिदानंद परमात्मा तो न दृश्यते, जगत् एव दृश्यते। सच्चिदानंद परमात्मा न दृश्यते, तस्य कारणं मायायाः आवरण शक्ति अस्ति। परमात्मानं आवृणोति। अनन्तरं विक्षेप शक्त्या तत्र एव परमात्मनि संपूर्णं जगत् उत्पादयति, दर्शयति इति। यथा बहिः बाह्य देशे इति, तथैव अस्माकं देहं स्वीकुर्मः। देहात् बहिः यदस्ति तत्सर्वं बाह्यं। देहे अन्तः यदस्ति तत्सर्वं अन्तः इति। एवं अन्तः अपि पश्यामः चेत् अन्तः अपि भेदम्। अन्तः अपि भेदम् इत्युक्ते स्थूलदेहः, सूक्ष्मदेहः, कारणदेहः। कारणदेहे एव सूक्ष्मदेहे एव, सूक्ष्मदेहे पंचज्ञानेन्द्रियाणि, पंचकर्मेन्द्रियाणि, पंचप्राणाः, मनः, बुद्धिः, चित्तम्, अहंकारः इति सर्वं स्वीकृत्य सूक्ष्मदेहः। अत्र सूक्ष्मदेहः एव लिंगदेहः। लिंगदेहः, लिंगदेहे परमात्मनः, ब्रह्म परमात्मनः छायां प्राप्य आभासं स्वीकृत्य लिंगदेहः यद्यपि जड़पदार्थः, तथापि यद्यपि जड़ं, तथापि लिंगदेहः चेतनवत् प्रतीयते। अर्थात एतत् सर्वं यत् विज्ञानमत्र उच्यते तत् अन्तः। परन्तु वयं कथं पश्यामः? अहमिति यदा पश्यामः तदा देहमधिकृत्य एव पश्यामः। स्वात्मनि अपि अस्माकं दृष्टिः अहं विद्वान्, अहम अज्ञानी, अहम पंडितः, अहम वेदज्ञः, अहम वेदच्छात्रः, अहम वेदान्तच्छात्रः, अहम नाहम नैयायिकः, अहम वैद्यः, यन्त्रज्ञः इति भिन्न भिन्न रूपेण अस्माकं यत् दर्शनमस्ति, एतत् दर्शनम् अस्माकम्, एतत् दर्शनं यदस्ति तत् अन्तः यत् प्रत्यगात्मस्वरूपम् अस्माकं तत् विस्मृत्य तत्र वयं तादात्म्येन अनात्मानं स्वीकृत्य भिन्न भिन्न रूपेण पश्यन्तः भवामः। अत्र ब्रह्म परमात्मा यदस्ति एषः
तत्र ब्रह्म परमात्मनि आवरणम् इत्युक्ते तत्र देहः आत्मा च इन्द्रियाणि आत्मा च मनः आत्मा च बुद्धिः आत्मा च इति पृथक पृथक दर्शनं नास्ति, परंतु बुद्धिम अधिकृत्य अहम अहंकारः एवमेव मनः अधिकृत्य इन्द्रियाणि अधिकृत्य देहम अधिकृत्य अस्माकं परिचयः अस्ति। वयं तथा न पश्यामः, पृथक पृथक रूपेण न पश्यामः, अर्थात दृश्यम दृश्यकोटौ नास्ति, परंतु दृश्यम द्रष्टा इति द्रष्टरि वर्तते इति भेदं न पश्यामः। तदेव अत्र उच्यते अन्तः दृक् दृश्ययोः भेदं आवृणोति एषा या शक्तिः सा शक्तिः माया शक्तिः अस्ति, माया शक्तेः आवरण शक्तिः इति उच्यते। एषा आवरण शक्तिः एव संसारस्य मूलं कारणम्। स्पष्टमेतत्। एषा आवरण शक्तिः एव संसारस्य मूलं कारणम्। अत्र आचार्यः यदा संसारस्य मूलं कारणम् इति वदति तदा अस्माभिः उपायः अपि मूलकारणे एव करणीयः भवति। इत्युक्ते मायायाः एषा शक्तिद्वयम् एतत् एकं किं करोति, एका शक्तिः ब्रह्म परमात्मानं चैतन्य घन आत्मानं आवृणोति इति आवरण शक्तिः। आवरण शक्तिः एव अस्माकं कृते मूलतया निदानार्थम् अस्ति। एतदर्थमेव अस्माभिः उपायः करणीयः। विक्षेप शक्तिः एषा या विक्षेप शक्तिः अस्ति, विक्षेप शक्ति विषये अस्माकं प्रयासस्य आवश्यकता नास्ति। अतः अत्र एतद् वाक्यं विशिष्य अत्र भगवता आचार्येण स्थापितम्। एषा एव आवरण शक्ति एव मायायाः संसारस्य मूलं कारणं विद्यते। उदाहरणं यथा रज्जुसर्पः, सर्पं पश्यामः, यदा सर्पं पश्यामः तदा दण्डं स्वीकृत्य सर्पमारणं करणीयमस्ति। यावदपि दण्डप्रहारं करोति सर्पः मरणं न प्राप्स्यति। सर्पः मरणं कदा प्राप्स्यते? यदा रज्जोः अथवा रज्ज्वायाः ज्ञानं भविष्यति। अर्थात सर्पमारणापेक्षया वृथा परिश्रमं कुर्मः तदपेक्षया केवलं रज्जु ज्ञानम् इति भवति चेत् पर्याप्तम्। अर्थात अज्ञान निवृत्ति करणीया भवति। यथा रज्जु सर्पे सर्परूपेण या प्रतीतिः अस्ति, रज्ज्वायाः अज्ञानेन अथवा रज्जोः अज्ञानेन एव अस्ति। अतः रज्जोः ज्ञानं प्राप्तव्यम् इत्युक्ते अज्ञान निवृत्तिः करणीया। अज्ञान निवृत्तिः करणीया इत्युक्ते तत्र आवरण भंगः करणीयः भवति। रज्जुः इत्यत्र अज्ञान रूपम् एतद् यत् आवरणमस्ति, ज्ञान प्रकाशेन अज्ञाननाशनं कृत्वा आवरणभङ्गं कृत्वा अनन्तरम् अस्माभिः किमपि करणीयं नास्ति। सर्पः तत्र न आसीत्, न च वर्तते, न च भविष्यति। एवमेव अत्रापि अस्माकं
आत्मनि आत्मज्ञानाय किं करणीयमस्ति? आत्मनः अज्ञाननिवृत्तिः करणीया अस्ति। अज्ञाननिवृत्तिः करणीया इत्युक्ते अज्ञानरूपा एषा या आवरणशक्तिः अस्ति, आवरणशक्तेः भङ्गः करणीयः भवति। आवरणशक्तिं नाशयति चेत्, आवरणभङ्गं करोति चेत् पुनः विक्षेपशक्तेः, एषा या विक्षेपशक्तिः अस्ति तदर्थं किमपि कर्तुं नास्ति। विक्षेपशक्त्यै प्रयासस्य आवश्यकता नास्ति। यतोहि रज्जुज्ञानम् अभवत् चेत् सर्पः स्वयमेव नष्टः। आत्मज्ञानम् अभवत् भवति चेत् अनात्मनः सृष्टिः स्वयमेव नष्टा भवति। एतत् अवगमनाय एव अत्र किमुच्यते, एषा शक्तिः संसारस्य कारणम् अस्ति। अर्थात् माया अत्र किं करोति? ब्रह्म परमात्मानं चैतन्यम् आवृणोति। चैतन्यम् आवृणोति तावत्पर्यन्तं समस्या तु न आसीत्, परन्तु अनन्तरं ब्रह्म परमात्मा चैतन्यं यदस्ति यत्तत्तु न दृश्यते, तस्य उपरि अन्यदेव किमपि दृश्यते। अतः अन्यदेव यत् किमपि दृश्यते इति अन्यत् प्रतीतिः तदेव जगतः, तदेव जगत्। अतः तस्य जगतः अर्थात् अन्य प्रतीतेः मूलं कारणं तु किमस्ति? मायायाः आवरण शक्तिरेवस्ति। अतः आवरणं दूरं कर्तुमेव प्रयासः अपेक्षते इत्यर्थः। एकवारं श्लोकस्य उच्चारणं कुर्मः। अन्तर्दृग्दृश्ययोर्भेदम् अन्तर्दृश्ययोर्भेदम् बहिश्च ब्रह्म सर्गयोः ब्रह्मसर्गयोः आवृणोत्यपराशक्तिः आवृणोत्यपराशक्तिः सा संसारस्य कारणम्। सा संसारस्य कारणम्। अतः अन्तः दृग्दृश्ययोः भेदः, बहिः ब्रह्मसर्गयोः भेदः इति एतद् यद् भेदद्वयमस्ति, एतयोः द्वयोः भेदयोः अत्र दर्शनं नास्ति। यतोहि माया तत्र आवरणशक्तिरूपेण किं करोति? आत्मानम् आत्मनः स्वरूपं सर्वम् आच्छादयति। एतस्मात् कारणात् तत्र आत्मनः प्रतीतिः नास्ति। आत्मनः प्रतीतिः नास्ति इत्युक्ते एतत्तु बोधयितुम् उक्तम्। वास्तविकतया किमस्ति? ब्रह्म परमात्मा, चैतन्य घन परमात्मा, परमात्मनः शक्तिः माया। माया एव संपूर्णं जगत् एतत् रचयति इति उक्तम्। इत्युक्ते सृष्टेः रचना माया द्वारा वर्तते। माया स्वयं जड़ रूपा अस्ति। अतः जड़ रूपा माया किमपि रचयितुं न शक्नोति। रचनार्थं चेतनत्वम् आवश्यकं, चेतनता आवश्यकी। अर्थात चेतनः एव रचनां कर्तुं शक्नोति। चेतनं ब्रह्म, माया जड़ रूपा। अतः जड़ रूपा एषा माया चेतन ब्रह्म आश्रयेण सृष्टिं रचयति। तस्मात् ब्रह्माश्रिता माया, ब्रह्माश्रिता आश्रिता ब्रह्माश्रिता माया इति उच्यते। मायायां शक्तिः अस्ति।
मायायाः एषा या शक्तिः सा शक्तिः यदा मायायाः इति उच्यते तदा माया च शक्तिः च इति पृथक् पृथक् नास्ति। तदा माया शक्ति इति द्वयं पृथक् वर्तते वा? नैव। माया एव शक्तिः। यथा मायायाः शक्तिः इति कथनेन तत्र माया च शक्ति च इति सम्बन्धेन द्वयोः पृथक्ता भवेत्, परन्तु पृथक्त्वं नास्ति। माया एव शक्तिः अस्ति। तथा परमात्मनः शक्तिः यदा उच्यते तदा परमात्मा च माया च इति पृथक् पृथक् अस्ति, पृथक् पृथक् नास्ति। इत्युक्ते सा माया अर्थात एषा या शक्तिः सा शक्तिः परमात्मनि एव अस्ति। यदि परमात्मा च माया च इति पृथक् पृथक् भवति तर्हि परमात्मा अपि वर्तते माया अपि वर्तते। तदा परमात्मा एकमेवाद्वयम् इति उपनिषदादयः यत् वदन्ति, वेदाः यत् आमनन्ति तत् मिथ्या भविष्यति, तत् असत्यं भविष्यति। वेदाः मिथ्यां किमर्थं वदेयुः? यत् वास्तविकं तदेव वदन्ति वेदाः। अतः तात्पर्येण माया च ईश्वरः च इति पृथक् किमपि भिन्न भिन्न रूपेण द्वयोः अस्तित्वं न संभवति। इत्युक्ते माया ईश्वरस्य एव शक्तिः अर्थात् ईश्वरस्य इति षष्ठी विभक्ति अस्ति। अतः विभक्ति अनुसारं संबंधः द्विनिष्ठः भवति, अर्थात मम संबंधः अपरेण सह। यथा मित्रं मम माता मम पिता मम भगिनी मम सखी मम सखा इति मम गृहं मम देशः इति वदामः चेत् एकत्र अहम् एकत्र मित्रम् इति। अतः द्वयोः मध्ये संबंधः, तस्मात् संबंधः द्विनिष्ठः इति उच्यते। तस्य कृते अपरस्य आवश्यकता भवति। अत्र द्विनिष्ठः इत्युक्ते द्वयम्, तदा अद्वयम् इति न भवति। परमात्मा अद्वयमस्ति इत्युक्ते एषा या परमात्मनः शक्तिः अस्ति माया, सा शक्तिः परमात्मनः पृथक् नास्ति इति अस्माभिः बोद्धव्यम्, ज्ञातव्यम्। परमात्मनः एषा शक्तिः। इदानीं माया तु त्रिगुणात्मिका अस्ति, परमात्मा स्वयं निर्गुणः अस्ति। त्रिगुणात्मिका माया, निर्गुणः परमात्मा। एवं चेत् अयम् एषा या सृष्टिः अस्माकं पुरतः वर्तते तस्याः सृष्टेः त्रिगुणात्मिकायाः सृष्टेः निदर्शनाय परमात्मा एव सृष्टिं निर्माति इति एतत् सर्वं शास्त्रदृष्ट्या तर्कदृष्ट्या सर्वं सिद्धं भवति। तस्मात् कारणात् अत्र एषा या शक्तिः अस्ति सा शक्तिः माया इति उच्यते। इत्युक्ते यदा आरभ्य माया इति पदप्रयोगः अभवत् तदा आरभ्य सृष्टिः इति अस्माभिः बोद्धव्यम्। संपूर्णम् अपि नाम रूपात्मकं जगत् पुनः माया द्वारा अग्रे प्राप्यते। एवं चेत् निर्गुण निराकारः परमात्मा एव माया शक्ति द्वारा सगुण साकारः इति उच्यते। सगुण साकारः परमात्मा माया शक्ति द्वारा एव विचारं करोति। किं विचारयति?
एकोऽहं बहुश्याम प्रजायेति इति विचारयति। अहमेकः अस्मि अनेकरूपेण भवामि। अतः इंद्रो मायया अर्थात माया द्वारा परमात्मा बहुरूपम प्राप्नोति। रूपो रूपो बहुरूपम बहुरूपता बहुरूपत्वम बहुरूपत्वम प्राप्य समग्र एषा सृष्टि समग्र भवति। एषा एव माया शक्तिः परमात्मनः शक्तिः समग्र सृष्टि रूपेण एतद्यत् निर्माणस्य मूलं कारणमस्ति। तदा माया शक्तिः द्विधा विभज्य कार्यं करोति। परमात्मनि परमात्मानं आवृणोति, पुनः तत्र एव ब्रह्म परमात्मनि सृष्टिं रचयति इति अर्थम् अत्र दर्शयति आचार्यः। एषा व्यवस्था इति अस्माभिः वक्तुं शक्यते। आहत्य अत्र किमस्ति, आत्मस्वरूपबोधः प्राप्तव्यः भवति। अतः भिन्न भिन्न शास्त्राणि भिन्न भिन्न रूपेण वर्णनं कुर्वन्ति। सर्वेषां शास्त्राणां तात्पर्यमस्ति आत्मबोधः इति। अतः अन्यत् शास्त्रं पश्यामः चेत् तत्र काचित् अन्या व्यवस्था अपि भवितुमर्हति, वर्णयन्ति, परन्तु माया इति सर्वैः अङ्गीक्रियते। एषा माया इति उच्यते। आहत्य माया इत्युक्ते किं, परमात्मनः शक्तिः। वयं यदि जगति एतत् द्रष्टुमिच्छामः पश्यामः चेत् विष्णुः इति परमात्मा, शिवः इति परमात्मा, तथैव ब्रह्म इति परमात्मा यदा उच्यते तदा पार्वती लक्ष्मी सरस्वती इति माया। माया एव पार्वती रूपेण लक्ष्मी रूपेण सरस्वती रूपेण, परमात्मा एव विष्णु रूपेण शिव रूपेण ब्रह्मा रूपेण इति अस्माभिः बोद्धव्यम्। अतः देव्याः उपासना अस्माभिः यत् क्रियते सा परमात्मनः शक्तेः एव उपासना अस्ति। अतः सा एव शक्तिः आद्या शक्तिः इति उच्यते, क्रियाशक्तिः इति उच्यते। एषा एव शक्तिः ज्ञानशक्तिः इत्यपि यदा उच्यते परमात्मानमधिकृत्य ज्ञानशक्तिः उच्यते। एषा एव क्रियाशक्तिः परमात्मना एव संबंधं प्राप्य परमात्मनः संबंधं प्राप्य एव ज्ञानशक्ति क्रियाशक्ति सर्वं संभवति। अतः एतद्द्वारा एव समग्रं जगत् विरच्यते। एतद् यत् सूक्ष्मतया अस्माभिः विचारितं भवति चेत् अहं कः इति स्वरूपबोधः अस्माकं भवति। एतदर्थमेव अस्ति। अतः इदानीम् एतावता कियत् पर्यन्तम् अभवत्, एकं ब्रह्म परमात्मा, द्वितीयम् अंतःकरणम्, तृतीयं तस्मिन् अंतःकरणे परमात्मनः आभासः छाया चितिच्छाया। एतत्त्रयमधिकृत्य एकः कश्चन जातः। इदानीम् एषः यः एकः कश्चन जातः सः एव समग्रं व्यवहारं करोति। यः एषः कश्चन जातः अस्ति सः इदानीम् आत्मानम् अंतःकरणधर्मान् स्वीकृत्य जानाति। आत्मनः मूलस्वरूपं विस्मृतः। मूलस्वरूपविस्मृतेः कारणं किमस्ति, मायायाः आवरणशक्तिः अस्ति। मूलस्वरूपस्य स्थाने अन्यस्वरूपस्वीकरणस्य कारणं किमस्ति, मायायाः विक्षेपशक्तिः अस्ति।
इदानीं विक्षेप शक्ति आवरण शक्ति युक्तः अहं भवान् भवति किं कुर्मः अग्रे एषः मम सः भवतः एतत् तत् अहं भवान् भवति अहंता ममता इति सम्बन्धमधिकृत्य पुनः मनः इत्यादिभिः सह सम्बन्धमधिकृत्य सुखी दुखी देहेन सह सम्बन्धमधिकृत्य सूक्ष्म देहेन सह सम्बन्धमधिकृत्य एषः सर्वोऽपि व्यवहारः वर्तते अतः एषः यः व्यवहारः वर्तते सः व्यवहारः एतं व्यवहारं यः करोति सः अहम् इति अस्माभिः बोद्धव्यम् अतः सः तस्य एषः व्यवहारः अस्ति तं व्यवहारम् अधिकृत्य तस्य सः इत्युक्ते तस्य परिचयः इत्युक्ते व्यावहारिकः सः भवति इति एतम् अंशम् अग्रिमश्लोकद्वारा निर्दिश्यते तद्वयम् अनन्तरं पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवाद स्वामी जी। ओम ओम धन्यवाद स्वामी। धन्यवाद स्वामी जी। ओम नारायण। धन्यवादः स्वामीजी। ओम धन्यवाद स्वामी। ओम महोदय इदानीं तु बहवः जनाः इन्नसेण्ट् इति वदामः किल वयं कल्मिषरहिताः इति वदामः एवं भवन्ति तादृशजनाः तु आत्मस्वरूपज्ञानसमीपे सन्ति इति स्वीकर्तुं शक्यते वा एवं स्वीकर्तुं शक्यते वा समीपं दूरम् इति एतत् सर्वं सापेक्षिकमस्ति इति एकं। द्वितीयं यया दृष्ट्या प्रश्नः अस्ति तया दृष्ट्या अर्थात् प्रश्नदृष्ट्या चिन्तयामः चेत् निश्चयेन समीपे अस्ति इति वक्तुं शक्यते। यतोहि कालुष्यम् इत्युक्ते व्यवहारद्वारा एव प्राप्यते। व्यवहारेणैव व्यवहारसंस्कारेणैव कालुष्यम् इत्युक्ते रागद्वेषः इति मूलमस्ति। रागद्वेषः कथं प्राप्यते विषयोपभोगेन। विषयोपभोगः स्थूलः वा सूक्ष्मः वा अर्थात् संबद्धद्वारा संबंधं प्राप्य यथा आहारादीनां भोगः अस्ति आहारादीनां संबंधं प्राप्य तत्र रुचिकरम् अरुचिकरम् इति भवति। रुचिकरम् इति रागात्मकम् अरुचिकरम् इति द्वेषात्मकम्। तथैव जनैः सह संबंधं प्राप्य तेन सह व्यवहारं कृत्वा अयं मम कृते योग्यः अयम् अयोग्यः एषः सम्यक् एषः असम्यक् अतः तत्रापि रुचिकर्ता अरुचिकर्ता रागः द्वेषः इति प्राप्यते। एवं व्यवहारः अस्ति अर्थात् व्यवहारात् एव संबन्धात् एव रागद्वेष इति प्राप्तिः यदस्ति तस्मादेव किं भवति मालिन्यं भवति। मनसि एतत् सर्वं मालिन्यम् उच्यते। देहे पंकं स्थापयामः उत सुगन्धिलेप्यं चन्दनं स्थापयामः द्वयमपि मालिन्यमेव अस्ति। एकं मालिन्यं रुचिकरमस्ति
एकं मालिन्यम् अरुचिकरमस्ति। पापं वा पुण्यं वा द्वयमपि मालिन्यम् अस्ति। रागः वा द्वेषः वा द्वयमपि मालिन्यम् अस्ति। अत्र हृदयं यदि द्वेषरहितमस्ति, केवलं द्वेषरहितम् इति वदामः, रागयुक्तमस्ति इत्युक्ते सर्वेषां कृते अहम् उत्तमं करोमि, अहं करोमि चेत् मम आनन्दः भवति, प्रसन्नतां प्राप्नोमि, अतः सर्वं सम्यक् एव करोति, असम्यक् किमपि न करोति। यथा देहे चन्दनं सुगन्धं सर्वं स्थापयति, स्नानं करोति, स्वच्छं वस्त्रं स्थापयति, रोचते। मलिनं किमपि न रोचते। यथा तथैव व्यवहारे सर्वं समीचीनं रोचते, असमीचीनं किमपि न रोचते, बहु उत्तममस्ति। परन्तु रागः तु अस्ति एव। यावत् कालपर्यन्तं रागः अस्ति तदा सुखप्राप्त्यर्थम् आनन्दप्राप्त्यर्थं विषयेभ्यः अन्यजनेभ्यः अन्यद्वारा तस्य प्रवृत्ति भविष्यति। प्रवृत्तिः तु संसारः एव अस्ति। तत्र सर्वत्र सर्वः व्यवहारः संसारे एव स्थापयति। अतः आत्मानं त्यक्त्वा अनात्मानं प्रति एव तस्य गमनागमनमस्ति। भेदः केवलम् एषः अस्ति, द्वेषः अर्थात तस्य हृदये द्वेषादिभावाः न सन्ति इति। समीचीनम् उत्तमम्। परन्तु यदि रागद्वेषौ न स्तः तर्हि तस्य अंतःकरणं 100% शुद्धमिति वक्तुं शक्यते। अन्यथा 50%, 50 रागः 50 द्वेषः, 50 नास्ति 50 अस्ति। परन्तु द्वयमपि नास्ति चेत् अंतःकरणं शुद्धम्। अंतःकरणं शुद्धं चेदपि आत्मज्ञानम् अस्ति इति वक्तुं न शक्यते। आत्मज्ञानं तु भवितुं तस्य योग्यता अस्ति। यतोहि शुद्धम् अंतःकरणम् अस्ति। तदानीं यदि कश्चन आचार्यः, गुरुः, आचार्यः यदि वेदान्तं बोधयति तर्हि अनुक्षणं तस्य बोधः भविष्यति। यतः तत्र अन्ये विक्षेपाः न सन्ति। शान्तिः, मनसः शान्तिः अस्ति। सर्वम् अवगच्छेत्, स्मरेत्, अतः समीपे अस्ति इति वक्तुं शक्यते। अस्तु महोदय। अन्य प्रश्नः महोदय, भवद्भिः उक्तं तत् माया इति तु जडम् इति, परन्तु यदा वयं मायाशक्तिः इति वदामः तत्र जडपदार्थस्य शक्तिः न भवति, परन्तु परमात्मनः शक्तिः एव तदा चिन्तयामः वा मायाशक्तिः अपि? हाँ, मायाशक्तिः परमात्मनः शक्तिरेव अस्ति। यतोहि माया इति शक्तिः, तो परमात्मनः एव शक्तिः अस्ति मायाशक्तिः। अतः माया ब्रह्माश्रिता इति, ब्रह्माश्रया माया, अर्थात माया ब्रह्म आश्रित्य एव तिष्ठति, ब्रह्म आश्रित्य एव तिष्ठति। यथा शक्तिः च अनन्तरं यथा वयं वदामः शक्तिमान्, एषः विद्वान् अस्ति, तर्हि तस्य विद्वत्ता अनन्तरं सः द्वयं पृथक् पृथक् न भवति, तस्मिन्नेव तदेव भवति। तथैव शक्तिः, शक्तिः अनन्तरं शक्तिमान् इति द्वयोः भेदः नास्ति। शक्तिमान् तदा एव उच्यते यदा शक्तिसम्पन्नः अस्ति, शक्तिः तस्मिन्नेव भवति। तथैव ईश्वरस्य शक्तिः यदा उच्यते तदा ईश्वरः पृथक् इति गणनीयं न भवति। ईश्वरस्य एव शक्ति, अर्थात ईश्वरः एव शक्तिमान् इति। यथा हस्ते त्रिशूलम् अधिकृत्य अथवा भुशुण्डिम् अधिकृत्य ताडनं करोति तदा तस्य भुशुण्डिः शक्तिः अस्ति। भुशुण्डिः तु अद्य अस्ति श्वः न भवेत्। परन्तु परमात्मनः शक्तिः परमात्मनः एव शक्तिः अस्ति, परमात्मनि एव अस्ति। अर्थात परमात्मनि अस्ति यथा चषके जलं भवति तथा नास्ति। एतदर्थं परमात्मनः शक्तिः इति व्यवहारः अस्ति।
परंतु परमात्मा एव तत्र तत्शक्तिरूपेण इति। अतः माया इति शक्तिमान् इति नास्ति, परन्तु परमात्मनः शक्तिः हाँ इति एकः अंशः इव वयं चिन्तयितुं शक्नुमः हाँ, माया। शक्नुमः। अतः परमात्मा मायापतिः इति उच्यते। परमात्मा मायापतिः, मायापतिः वदामः अथवा सर्वशक्तिमान् वदामः। धन्यवादः। तर्हि समानसमये वयं देव्याः स्तोत्रम् एतद् पश्यामः चेत् ललितासहस्रनामे अपि तत्र देवी सर्वशक्तिशालिनी, सा ब्रह्मस्वरूपिणी इति उच्यते। तत्र कथं समन्वयं कथं भवति? तथैव यथा जीवः अहं भवान् भवति ब्रह्म एव, तथैव माया अपि ब्रह्म एव अस्ति। अतः ब्रह्मस्वरूपिणी इति उच्यते। ब्रह्म परमात्मानं विहाय किमपि नास्ति। अत्र द्वैतं पश्यामः तदा शिवः शक्तिः इति पृथक् पृथक् दृश्यते। अद्वैतं पश्यामः तदा शिवः एव अथवा शक्तिरेव, किमपि वदतु। शक्ति चेत् शिव एव, शिव चेत् शक्तिरेव। अतः एतत् सर्वं बोधयितुमेव परमात्मा अर्धनारीश्वर रूपम् अस्माकं पुरतः स्थापितवान्। अयि भोः अहमेव अस्मि, पश्यतु मम वामभागः पार्वती अस्ति, देहस्य दक्षिणभागः अहं शिवः अस्मि। अतः शिवः पार्वती यदा वामपार्श्वे उपविष्टा पार्वती, पार्वत्याः दक्षिणपार्श्वे उपविष्टः अहम् इति तदेव मम देहं पश्यति चेत् मम देहस्य वामभागः पार्वती, दक्षिणभागः मम देहस्य अहमिति इति यदा दर्शयति तस्य तात्पर्यम् एतदेव अस्ति। केवलं दृष्टिभेदः अस्ति। अतः दृष्टिं सम्यक् कुर्मः चेत् एकमेव, नास्ति किमपि। परम् एतत् ज्ञातव्यम्, माया एव भवती यदिच्छति तद् दास्यति। हाँ, माया दास्यति, परन्तु स्वामी परमात्मा अस्ति। माया स्वयं जडस्वरूपा अस्ति, परमात्मानं विहाय न। अतः जडस्वरूपा माया किमपि कर्तुं न शक्नोति, परन्तु ब्रह्म परमात्मा अस्ति, तेन सह अस्ति, अतः सर्वं कर्तुं शक्नोति। सर्वं कर्तुं शक्नोति, यदि किमपि इच्छति चेत् माया एव दास्यति। अतः बन्धनमपि माया ददाति, मोक्षमपि माया दास्यति। तस्य ज्ञानद्वारा एव मोक्षार्थं माया दास्यति इत्युक्ते तदा माया एव मोक्षनिमित्तं सहायमपि करोति। या माया आवरणशक्त्या ब्रह्म आवृणोति, सा एव माया स्वस्य आवरणशक्तिं स्वीकर्तुमपि शक्नोति। मायायाः कृपा प्राप्यते चेत् अतः देव्याः प्रार्थना करणीया, अस्ति, पूजा करणीया। हाँ, परन्तु देव्याः समीपं यद् इच्छति तद् दास्यति। आम्, पुत्रपौत्रीम् इच्छति तद् दास्यति, सन्ततिम् इच्छति दास्यति। एतस्मिन् जन्मनि न चेत् अग्रिमजन्मनि दास्यति। द्रौपद्याः कथा वर्तते खलु। द्रौपदी पंचवारं तपस्यां, शिवस्य तपस्यां कृत्वा पति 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 इति पंचवारं उक्तवती। अतः तस्मिन् जन्मनि तु पति एकः अपि न प्राप्तः, परन्तु अग्रिम जन्मनि पंचपतयः अभवन्। द्रौपदी शिवस्य आराधना द्वारा एव, अतः आराधनायाः परिणामेन एव पंचपतीनां प्राप्तिः आसीत्। वयम् उपासनां कुर्मः, याचनां कुर्मः, एतस्मिन् जन्मनि न चेत् अग्रिमजन्मनि ददाति, निश्चयेन प्राप्यते एव। इदानीमेव प्राप्यते इति आवश्यकं नास्ति। अतः तदपेक्षया मोक्षं ददातु इति वदामः, आवरणं दूरं करोति इति वदामः,
अहं स्वरूपं पश्यामि इति, अहं स्वरूपे तिष्ठामि इति वदामः चेत् माया अस्तु स्वीकरोतु पुत्र इति कृत्वा ददाति। अस्तु महोदय, धन्यवादः। मिलामः तर्हि। अस्तु। ओम्।